अथ षष्ठोऽध्यायः ॐ नागाधीश्वर विष्टरं फणिफनो तंसोरुरत्नावली भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडाम्बरां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ॐ ऋषिर्वाच इत्याकर्णमचो देव्याः सदूतो मर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरा तस्य दूतस्य तद्वाक्य माकर्ण्या सुरराट्टतः सक्रोधा प्राह दैत्यानाम् अधिपं धूम्रलोचनम्। हे धूम्रलोचनासु त्वं स्वसैन्य परिवारितः तामानय बला दुष्टां हे साकर्षन्विह बलां तत्परित्राणः कश्चित् यदि वत्तिष्ठते परः स हन्तव्यो मर्ववापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाद्यक्तस्तता सिद्धं स दैत्यो धूम्रलोचना मृता षष्ठ्यासहस्राणां असुराणां मृतं ययौ। स दृष्ट्वा तां क्रो देवीं त्वयिनाचल संस्थितां जगादुच्चै प्रयाहेति मूलं सुम्भले सुम्भयो न चेत् प्रीत्याद्भवति मद्भट्टानुपैष्यति ततो बलान्याम्येषाकर्षन्विह बलां। देव्यो वाच दैत्येश्वरेण प्रहितो बलवान् बल संभृतः बलान्यसीमामेवं ततः किं ते करोम्यहम्। ऋषिर्वाच इत्युक्तः सुप्रधावत्ता मसुरो धूम्रलोचना हुङ्कारेणैव तं भस्म सा चकाराम् विघाततः अत क्रुद्धं महासैन्यम् असुराणां वृथाम्बिका बवर्ष सायकैस्तीक्ष्णैस्तथा शक्तिपरस्वदै ततो दुत्सटः कोपात् कृत्वा नादं सुवैरवं पपातासुरसेनायां सिंहो दिव्या स्ववाहनः कांश्चित् कडप्रहारेण दैत्यानाशेन चापणाम् आक्रम्य चाधरे नान्यां सजघान महासुरान् केषाञ्चित् पाठयामास नखैकोष्ठानि केसरे तथा तदप्रहारेण शिरां स्वीकृतवान् पृथक् विच्छिन्न वाव शिरसः कृतास्ते न तथा पडे बभौ च रुधिरङ्कोष्ठा धन्येषां धृतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेन दिवोपिना श्रुत्वा तं सुरं देव्या नीतं धूम्रलोचनं बलं च चैतं कृष्णं देवी केसरिणा कृतः। चुकोपदैत्याधिपति शुम्भा प्रस्फुरिताधरा आज्ञापयामास चतौ चण्ड मुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्भौ हि परिवारितौ तत्र गच्छत् गत्वा च सा समानियतां लघु केशे स्वाकृष्य बद्ध्वा वा यदि वा संशयो युधे तदा शीर्षायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तां थाम्बिकाम्। ॐ श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शुम्भ निशुम्भ सेनानी धूम्रलोचन नाम षष्ठः। ॐ तत्सत् ॐ तत्सत् ॐ तत्सत्। अथ सप्तमोऽध्यायः ध्यानम्। ॐ ध्याये अङ्गरत्नपीठे शुककलपठितं श्रृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कह्लाळावद्धमालां नियमितविरसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासिभालां। ॐ ऋषिर्वाच आद्यक्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गवलोपेता ययोरभ्युद्धतायुधा दद्रिश्रुते ततो देवी मिखद्धासां व्यवस्थितां सिंहस्योपरि शैलेन्द्र शृङ्गे माति कञ्चने ते दृष्ट्वा तां समादातु
मुद्यमं चक्ररुद्यता आकृष्य चापासि धरास्तथाने तत्समीपगा तथा कोपञ्चकारोच्चै इडम्बिका चान्तानळीन् प्रति कोपेन चास्यापदनं मषीवर्णमभूत्तदा भ्रेकुटे कुटिलाप्तस्या ललाट फलकादृतं काली करालवदना निष्क्रांता सिपासिनी विचित्र खट्वांधरा नरमाला विभूषणा द्वीपी चरम परिधाना सुष्मांसाति भैरवा अति विस्तार वदना जिह्वा ललन भीषणा निमग्ना रक्त नयना नादा पूरित दिग्मुखा सावेगेनाधिपतिता घातयन्ति महासुरान् सैन्ये तत्र सुराणिना मभक्षयत् तद्वरम् पार्श्वेग्रहान् कुस्त्रायो घण्टा समन्विताम् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव युधं तुर्गैः रथं सारथिना सह निक्षिप्य वक्रे दस्तैश्चर्मयन्त्यति भैरवम् एकं जग्राह केशेषु ग्रीवायापथ चापणम् पादेना प्रम्य चैवान्या मूर्धान्यमबोधयत् तैर्मुक्ताञ्च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन जग्राहरुषादशनैर्मथितान्यपि बलिनां तदबलं सर्वम् असुराणां दुरात्मनां ममर्दा भक्ष्यच्चान्या नन्यांश्चाताडयत्तथा असिनानि हिता केचित् केचित् खट्वाङ्गताडिता जगमुर्विनाशमसुरा दन्ताग्राह्यतास्तथा शरीर तद्वलं सर्वं असुराणां निपातितं दृष्ट्वा चण्डो विदुद्राव कांकालिमति भीषणम् सर्वर्षै महाभीमे भीमाक्षी तां महासुरा छादयामाश्चक्रैश्च मुण्डै मुण्डा चित्तैः सहस्रशः तानि चक्राणनेकानि विष्मानानि तन्मुखं बहुर्यथार्कबिम्बानि शुबहूनि घलोदरं ततो जहासातिरुखा भीमं भैरवनादिनी कालीकरालवक्त्रान्तर् दुर्दर्शदस्नोज्ज्वलाः उत्थाय च महासिंहं देवी चण्डमथावता गृहीत्वा चास्य केशेषु शिरस्तेना शिरच्छिरत् अथ मुण्डोऽव्यधावत्तां दृष्ट्वा चण्डं निपादितं तमप्यपाति यद्भूमौ सा खड्गाभीतं रुषा हत्से संतता सैन्यं दृष्ट्वा चण्डं निपादितं मुण्डं चास महावीर्यं दिशो भेजे भयातुरम् शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहास मिश्रमिभ्यत्य चण्डिकां मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धे यज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिरुवाच तावानि तौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणि ललितं चण्डिका वच यस्माच्चण्डं च मुण्डं च गृहीत्वा तमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये चण्डमुण्डवधो नाम सप्तमः ॐ तत्सत् ॐ तत्सत् ॐ तत्सत् अथ अष्टमोऽध्यायः ॐ अरुणां करुणातरङ्गिताक्षिं धृत्पाशाङ्कुशपानचापहस्तां अनिमादिभिरावृतां मयूखैः रहमित्येभिभावये भवानिम् ॐ ऋषिर्वाच चण्डी च नीति दैत्ये मुण्डी च विनिपादिते बहुलेषु च सैन्येषु छैतीश्वरसुरेश्वरः ततः कोपपराधेन चेता सुम्भ्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानाम् आदिदेशः अद्य सर्वबलैर्दैत्या खड्सीतिरुदायुधा कम्बूनां चतुर्षि कम्बूनां चतुर्षीते मृयान्तु स्वभैर्मृता कोटिविडयानि पञ्चाशत् असुराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालकातौघृगा मौर्याः कालकीया तथासुराः युद्धाय सज्जा निर्यान्तु काज्ञया त्वरितामवा इत्याज्ञाप्यासुरपतिः शुम्भोभैरवशासनः निर्जगामासैन्या सहस्रैः बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमद्भीषणं ज्यासुरैः पूरयामास धरणी गगनान्तरम्
तथा सिंहो महानाद मति विकृतवान नृपा घंटा सुनेन तन्नाद मम्बिका चोप बृंगयत धनुर्या सिंह घंटानाम नादा पोड़ी दिमुखा निनादे भीषणै काले जिज्ञे निस्तारितानना तथेन्द्रस्य च सप्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययोः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्ति रसुरान् युद्धमाययौ हंसयुक्तयुमानाग्रे साक्षसूत्रकमण्डलौ आयाता ब्रह्मणा शक्तिः ब्रह्माणि सा विधीयते माहेश्वरी निशारूढा त्रिशूलबलधारिणी महायवलया प्राप्ता चंद्ररेखा विभूषणा कौमारी शक्ति हस्ता च मयूर बलवाहना युद्धम अभ्याय दैत्या नंबिका रूपिणी तथा वैष्णवी शक्ति गरुड़ो बड़ी संस्थिता संघ चक्रदा सारंग खड़ग हस्ता विपाय यज्ञवाला समतुलं रूपं या विभ्रतो हरे शक्ति साप्याय तत्र वाराहिं विभ्रति तनु नारसिंहेन सिंहस्य विभ्रति सदृशं वपुः प्राप्ता तत्र सदाक्षेपा क्षिप्त नक्षत्र संगति वज्रहस्ता धैवेन्द्री गजराजो परिस्थिता प्राप्ता सहस्रनयना यथा सक्रस्त धैवसा ततः परिवृतस्ताभिषाणो देवशक्तिः हन्यन्तामसुरा शीघ्रं मम प्रीत्या चण्डिकां ततो देवि शरीरे ततो देवि शरीरात्तु विनिष्क्रान्तात् भीषणा चण्डिका शक्तिरत्युग्रा शिवा सतनिनादिनी सा चाह धूम्रजटिल भीषाणमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भन शुम्भयो ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिता त्रैलोक्यमिन्द्रो ललितां देवां सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छथ बलावले पादथ चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छत्रिप्यन्तो मच्छिवापि शितेन वा यतो नियुक्तो दैत्येन त्या देव्या शिवा स्वयं शिवदूती इति लोकेऽस्मिन् तथा सा ख्यातिमागता तेऽपि श्रुत्वा वचो देव्याः सर्वाख्यातं महासुराः अमरसा पूरिता जगमो यत्र कात्यायनी स्थिता तथा प्रथमेवाग्रे सरसदृष्टिवृष्टिः वर्कोरुद्धतामरखास्ताङ्गे मुमरारयः सा च तान् प्रहितान् बाणान् चूलशक्ति परस्वधान् चिच्छेदले हयाग्माता धनुर्मुक्तिर्महेशुः तस्या कृतस्था काले शूलपात्रविधारितान् खट्वान् बोधितांश्चार्यन् कुर्वती व्यचरत्तदा कमण्डलूजलाक्षेपा हतबीर्जान् हतौजसा ब्रह्मान् चाक्रवच्छत्रून् येन येन स्मृतावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी यज्ञान्जघान कौमारी तथा सत्यातिगोपना ऐन्द्री पुरुष्पातेन सत्सो दैत्यदानवाः पितुर्विदाडिता पृथिव्यां रुधिरोगप्रवर्षिणः कुण्डप्रहार विध्वस्ता दंष्टाग्रच्छद्भक्षशः बाराः मूर्त्या निमित्तंश्चक्रेण च विदाडिताः नखैर्विदाडितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंहीश्चाराजौ नागपुरदिगम्बरा चण्डाट्टहासेरसुराः सेवदोत्यभिदूषिताः पेतो पृथिव्यां पतितां तांश्चखादाथ सातदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरां दृष्ट्वाभ्युपायुर्विधये नेसुरदेवाणि सैनिका पलायन परां दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याय क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर् यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः
युधे सागदा पाने इंद्र सत्या महासुरा ततश्चंद्री सुभद्रेना रक्त बीज मताडयत कुल सेना तस्यासो बहुसुश्राव सोनितम समुत्तस्तु ततो योधास्तद्रूपास्तत् पराक्रमाः यावन्तः पतितास्तस्य शरीरात् रक्तबिन्दवा तावन्तः पुरुषा जातास्तद्वीर्यवर्जितक्रमाः ते चापि युधुस्तत्र पुरुषा रक्तसंभवा समन्मात्रविरक्तिग्रा शस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरोजला भवाः रक्तं पुरुषास्ततो जाता सहस्रशः वैस्तरी समणे चैनम चक्रे नामी जघानः गदया ताडयामास इन्द्रितं सुरेश्वरम् वैष्णवी चक्र भिन्नस्य रुद्रस्राव संभवै सहस्रशो जगव्याप्तं तद्रुमानै महासुरै सत्या जगान कौमारी वाराही चतुर्भासिना माहेश्वरी सुरेण रक्तबीजं महासुरम् स चापि गदया दैत्या सर्वा एवाहन पृथक् मात्रे कोऽपि समाविष्टो रक्तबीजो महासुरः तस्या तस्य बहुधा शक्तिशूलादिभिर्भुवि पपात्यो वै रक्तौ घस्तेन संचत् सोऽसुराः तैश्च असुरासिक सम्भूतै रसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमा जगमुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपात सम्भूतान् रक्तबिन्दुन् महासुरान् रक्तबिन्दो प्रतिच्छत्वं वक्त्रेणानेन वेगिना भक्ष्यन्ति चरणे तदुत्पन्नान् महासुरान् एवमे सचयं दैत्या क्षीणरक्तो गमिष्यति भक्ष्यमानास्त्वया चोरा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां तो देवी सुमलेनाबीजभानकं मुखेन कालीयज्ञे रक्तबीजस्य शोणितं ततो सा वा जगानाथ गदया तत्र चण्डिकां न चास्या वेदनां चक्रे गदापातुल्पिकामपि तस्यादस्य देहातो बहुसुश्रावशोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गतायेष्य रक्तपातान् महासुरा तान् शखादात् चामुण्डा उपौ तस्य च शोणितम् देवशूलेन वज्रेण बाणैरसविरिष्टिभिः जघान रक्तबीजन्तम् चामुण्डा तेन शोणितम् सौपात महीपृष्ठे शस्त्रसङ्ग समाहतः नीरक्तश्च महीपाला रक्तबीजो महासुरा ततस्ते हर्षमतुला मवापुस्त्रदशा नृप तेषां मातृगणो जातो ननर्था श्रीमदोद्धतौ श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये रक्तबीजमधो नाम अष्टमः ॐ तत्सत् ॐ तत्सत् अथ नवोऽध्यायः ध्यानम् ॐ बन्धूककाञ्चन निभङ्गरुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डै बिभ्राणबिन्दुसकलाभरणं त्रिनेत्र मरधाम्बिके समनि सम्बपुराश्रयामि ॐ रजोवच विचित्रमिदमाख्यातं भगवन् भवता मम दिव्याश्रितमाहात्म्यं रक्तबीजवधाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपादिते चकार शुम्भो यत्कर्मां शुम्भश्चातिकोपला ऋषिर्वाच चकार कोपमतुलं रक्तबीजे निपादिते शुम्भासून् शुम्भश्चाते शून्येषु चाहवे अन्यमानं महासैन्यं विलोक्यामरसमुद्वान् अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया तस्यागृतशतापृष्ठे पार्श्वयोश्च महासुरा सन्दष्टौष्ठ पुटा क्रुद्धा हन्तुं देवीमुपायोः आजगां महावीर्या शुम्भो विश्वबले मृता निहन्तुं चण्डिकां कोपात् कृत्वा युद्धन्तु मातृभि ततो युद्धमतीवासे देव्या सुम्भनिशुम्भयो सर्वसमतीवोग्रं मेघयोनिविवर्षतो चिच्छेदास्तांशलांस्ताभ्यां चण्डिका स्वस्वरूपकरै ताडयामासचाङ्गेषु शस्त्रौघैर्सुरेश्वरौ निशुम्भो निस्तङ्खड्गं चर्मचादाय सुप्रभम् अताडयन् मृगलिसिंहं देव्या वाहनमुत्तमं ताडिते वाहने देवी
सुरप्रेणासि उत्तमं यशुम्भस्यासि चिच्छेदा चाप्यश्च चन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेप सोऽसुरा तामप्यसन्धा चक्रे चक्रेणाभिमुखागताम् कोपाद्मातोऽनुशुम्भोथा शूलं जग्राह दानवः आयातं मुष्टिपातेन देवी तच्चाप्य चूर्णयत् आविद्याद्गदां सोऽपि चिक्षेप चण्डिकां प्रति शापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता तथा परशु हस्तं तमायां तं दैत्य पुंगवं आहत देवानं गैर्पात्यत भूतले तस्मिन् निपैते भूमौ निशुम्भे भीम विक्रमे भ्रातरतीव संरुद्धा प्रयौ हन्तुमम्बिकां सार्थस्थस्तथात्युच्चै गृहीत परमायुधै भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभा तमायां तं समालोक्य देवी शंखम वादयत् ज्या शब्दं चापि धनुषश्चकारातिरदुःशहम् पूर्णयामास प्रभुः द्विजघण्टास्वनेन च समस्त दैत्यसैन्यानां तेजोवद्विधायिना तथा सिंहो महानादैस्त्याजितेव महामदै पूर्णयामास गगनं गान्तथैवादिषोदशा तथा काले समुत्पत्य गगनं क्षमां ताडयत् कराभ्यां तन्निनादेन प्राक्सुनास्ते तिरोहिताः अट्टाट्टहा शिव शिवं शिवदोती चकारः तैः शब्दैरस्वास्त्रेषु शुम्भाकोपं पडङ्गयौ दुरात्मं तिष्ठतिष्ठेते व्याजहाराम्बिका यदा तदा चेत्तेवीतं देवैराकाश संस्थितै शुम्भेनागत्य या सत्येर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभा सा निरस्ता मौलिकया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातनी सुलोभोरो चित्मानुपनीपते शुम्भमुक्ताञ्छरां देवी शुम्भस्तत्प्रयिताञ्छरां तिच्छेदस्वसुरैरुग्रैः शतशोधसहस्रशः तथा सा चण्डिका क्रुद्धा शूलेनाभिजघानतं स तदा भीतो भूमौ मूर्छितो निरुपातः ततो निशुम्भा सम्प्राप्य चेतनामात्रकार्मुका आजघानशरीर देवीं कालीं केशरीणं तथा पुनश्च कृत्वा बहुना मयुतं धनुजेश्वरा चक्रायुधेन स्थापयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिने तिच्छेदतां चक्राणि स्वासरैः सायकांशतां ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वैहन्तुं गत्यसेना समामृता तस्यापतत एवासो गदां चिच्छेद चण्डिका खड्गेन सिद्धारेण सजशूलं समादरे शूलहस्तं समायान्तं निशुम्भमृढार्दनं हृदि विद्यादशूलेन वेगाविद्धेन चण्डिका भिन्नसितशूलेन हृदयान्यसिगोपर महाबलो महावीर्यस्तिष्ठेति पुरुषोवरं तस्य निष्क्रान्तो देवी प्रहस्य स्वर्णवत्तता शिरश्चिच्छेदखड्गेन ततो सावपतद्भुवि तथा सिंहश्च खाद्युग्रं दंष्ट्राच्छुण्डशिरोधरान् असुरांस्तांस्तथा काले सिन्धुतीर्थापरान् कौमारी सतिर्भिन्ना केचिन्ने सुरमहासुरा ब्रह्माणि मन्त्रपूतेन त्वयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्ना वेतुस्तथापणे वाराहितुण्डघातेन केचिच्चूर्णे कृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्या दानवा कृता वज्रेण चन्द्रहस्ताग्रा विमुक्तेन तथा पडे केचिद् विनेशुरसुराः केचिन्नष्टा महाहवा भक्षिता शापणे काले शिवदूतीन्द्राधिपैर्यो श्रीमार्कण्डेय पुराणे शावर्णिके मन्वन्तरे देवी महात्म्ये त्रिशुम्भवतो नाम नमः ॐ तत्सत् ॐ तत्सत् अथ दशमोऽध्यायः ध्यानम् ॐ उत्तप्त हेम रुचिरां रविचन्द्रवहने नेत्रां धनुःसरयुताङ्कुशपाशशूलम् रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखम् ॐ ऋषिवच निशुम्भं नेतं दृष्ट्वा भ्रातरं प्राणसंवितं
హన్మాలం బలం చైవ సుమ్రకు దోర విద్వచ బలావలేపా దుష్టే త్వం మా దుర్గే గర్వమావహ అన్యాసాం బలమాశ్రిత్య యుద్ధసే యాతి మానని. దేవ్యోవాచ ఏకైవాహం జగత్యత్ర ద్వితీయా కామమాపరా పశ్చైతా దుష్టమజ్జేవ సంతు మద్విభూతయ తథాస్మస్తాస్తా దేవ్యో బ్రహ్మాణి ప్రముఖాలయం తస్యా దేవ్యాస్తనౌ జగమూఢేకైవాసీత్ తదాంబికా. దేవ్యోవాచ అహం విభూత్యా భవే రేణుపేణ్యదాసితా తత్సంహృతమయైకైవ తిష్టామ్యాజౌ స్థిరో భవ. ఋషిరువాచ తథా ప్రవృత్తే యుద్ధం దేవ్యా సుంభస్య చోభయో పశ్యతాం సర్వదేవానాం అసురాణాం చ దారుణం సర్వణసైస్తైః శస్త్రైస్తథాస్త్రైశ్చైవ దారుణైః తతో యుద్ధమనుభూయ సర్వలోకభయంకరం. దేవ్యాన్యస్త్రాణి సత్సో ముంచేయాన్నథాంబికా భవంజతాని యత్నందస్తత్ప్రతిఘాతకర్త్రివే. ముక్తాని తేన శాస్త్రాని దివ్యాని పరమేశ్వరే భవంజలిలేవోగ్రహంకారోచ్చారణాదివి తథా సరస్వతీ దేవి మాచ్ఛాదయ సోసురా సాపితకుపిదా దేవి ధనుశ్చిచ్ఛేద చేషుభి చిన్నే ధనుషిగత్యేంద్రస్తథా శక్తి మథాదవే చిచ్ఛేద దేవి చక్రేణ తామప్యస్య కళిస్థితాం తథా ఖడ్గోపాదాయ సచ్చంద్రం చ భానుమత్ అభ్యధావత్ తదా దేవి దైత్యానాం మదిపేశ్వరః తస్యాపతత్ ఏవాసో ఖడ్గం చిచ్ఛేద చండికా ధనుర్ముక్తైస్తైర్వాణైశ్చరణచారణకళామలం. హతాశ్వాస తదా దైత్యశ్చిన్నధన్వామిసారథీ జగ్రాహ ముద్గరం ఘోరా మంబికా నిదనుద్ధత చిచ్ఛేదాపస్తస్తస్య ముద్గరం నిశ్చైసరై తథాపి సోభ్యధావత్తాం ముష్టిముద్యమ్య వేగవాన్. శాముష్టిం పాతిరామాస హృదయే దైత్య పుంగవ దేవ్యాస్తం చాపి సా దేవీ తలే నోడస్య తాడయత్ తల ప్రహారా భీతో నిపాతమహీ తలే సా దైత్యరాజ సహసా పునరేవోత్ ఉత్పత్తి చ ప్రగీజోచ్చై దేవీం గగనమాస్థిత తత్రాపి సా నిరాధారా యోధేతి చండికా నియుద్ధం ఏతదా దైత్యశ్చండికా చ పరస్పరం చక్రతు ప్రథమం సిద్ధా ముని విశ్వేకారకం. తతో నియుద్ధం సుచిరం కృత్వా తేనాం వికాసః ఉద్భ్రాత్య భ్రామయామాస చిక్షేప ధరణి తలే సాక్షిప్తో ధరణి ప్రాప్య మూర్తిముద్యమ్య వేగితః అభిధావత్ దుష్టాత్మా చండికా నిరీక్షయా తమాయాంతం తో దేవీ సర్వజయజనేశ్వరం జగత్యాం పాతయామాస భిత్వా శూలేన వక్షసి శాదతాసు పాతోద్భ్యాం దేవి శూలా ప్రవిక్షత చాలయన్ సకలాం పృథివీం సాదుదీపాంస పర్వతాం తథా ప్రసన్నమఖిలం కతి తస్మిన్ దురాత్మని జగత్స్వాస్థమతి వాప నిర్మలం చావన్నవ. ఉత్పాత మేఘాస్ఫులితాయ ప్రాగా సంస్థే సమమేవు సడితో మార్గవాహిన్యస్తథా సంస్థత్ర పాతితే తథో దేవగణా సర్వే హర్ష నిర్భర మానసా బహుగుణితి తస్మిన్ గంధర్వా లలితం జగు అవాదయం సథైవాన్యే నందితుశ్చాప సరోగణ బహు పుణ్యా సతావాత సుప్రభో బుద్ధివాకర జజ్జలుష్యాగ్రయ శాంతా శాంతా దీర్ఘనిత స్వరా. ఓం శ్రీ మార్కండేయ పురాణే శావర్ణికే మన్వంతరే దేవీ మహాత్మే శుంభవధూ నాం దశమః. ఓం తత్సత్ ఓం తత్సత్ ఓం తత్సత్. అథ ఏకాదశోధ్యాయః ధ్యానం. ఓం బాలేడ విద్యుతి బిందు కిరీటాం తుంగ కుచాన్నే నత్రయుక్తాం స్మేరే ముఖిం వరే దాంకుశ పాసా వీతి కరాం ప్రభజె భువనేశిం. ఓం ఋషివచ దివ్యా హతి తత్ర మహాసురేంద్రే సేంద్రాసురా వన్ని పురోగమాస్తాం కాత్యాయనిం తుష్ట పురిష్ట లాభాద్వికా శివక్రాజ వికాసితాసా. దేవీ ప్రపన్నాటి హరి ప్రసీద ప్రసీద మాతర్ జగతోఖిలస్య ప్రసీద విశ్వేశ్వరి పాహి విశ్వం త్వమీశ్వరీ దేవి చరాచరస్య ఆధారభూత జగతస్త్వమేకా మహీ స్వరూపేణ యతస్థితాసి
अपान स्वरूप स्थिति आतु यही का दाप्याये ते कृष्ण वलन गरिंजे त्वं वैष्णवि शक्ति अंतरिया विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भूलोक्ति हेतु विद्या समस्ता स्तव देवी भेदा स्त्रिया समस्ता सकला जगत्सु तु यही कया तु ऋतमं भजन्तत् काते स्तुति स्तव्य परा परोक्ति सर्वभूताय यदा देवी स्वर्ग मुक्ति प्रदायिने त्वं स्तुता सुतये का वा भवन्तु परमोक्तया सर्वस्य बुद्धि रूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणे नमोस्तुते कलाकाष्ठादि रूपेण परिणाम प्रदायिने विश्वस्यो परतोक् शक्ति नारायणे नमोस्तुते सर्वमंगल मंगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बिके गौरी नारायणे नमोस्तुते सृष्टि स्थिति विनाशानां शक्तिभूते सनातने गुणाश्रये गुणमये नारायणे नमोस्तुते शरणागत दीनार्ता परित्राण परायणे सर्वस्यार्थी हरे देवी नारायणे नमोस्तुते हंस युति मावस्थे ब्रह्मा निरूपधारिणी कौसाम्बक्षये देवी नारायणे नमोस्तुते त्रिशूल चंद्रायणे महावृषभवाहिने माहेश्वरी स्वरूपे नारायणे नमोस्तुते मयूर कुक्कुटभृते महाशक्ति धरे नगे कौमारूप संस्थाने नारायणे नमोस्तुते संघ चक्र गदा शारदा गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणे नमोस्तुते गृहीत ब्रह्मा चक्रे दंशोधित वसुंधरे बाराह रूपिणी शिवे नारायणे नमोस्तुते नृसिंह रूपे नो प्रेमा हंतुं दैत्यान्तोद्यमे तैलोक्यत्राण सहिते नारायणे नमोस्तुते क्रीडिणी महामजे सहस्रनयनोज्ज्वले मृत्र प्राण हरे चंद्री नारायणे नमोस्तुते शिवदूते स्वरूपेण हत दैत्य महाबले घोर रूपे महारावे नारायणे नमोस्तुते दंशाकराल वदने शिरोमाला विभूषणे चामुंडे मुंडमथने नारायणे नमोस्तुते लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टि सुधे ध्रुवे महारात्रे महाविद्ये नारायणे नमोस्तुते मेधे सरस्वती बड़े भूते बाब्रवितामसे नियते त्वं प्रसीदे से नारायणे नमोस्तुते सर्वस्वरूपे सर्वेशे षड्शक्ति समन्विते भये व्यस्त्राहिनो देवी दुर्गे देवी नमोस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वे दिव्या कात्यायने नमोस्तुते ज्वालाकरालमत्युग्रा मशेषासुरसूदनं त्रिशूलं पातु नो भीते भद्रकाली नमोस्तुते हिनस्तिरक्तते यांसि स्वेनामुये जाजगत् सा घंटा पातु नो देवी पाप्यभ्यो न सुतानि वा असुरा सिद्ध सापंका चर्चितास्ति कुरुज्ज्वला शुभाय खलु भवतु चंडिके त्वामृता वयम् रोगान शेषान पहंसि तुष्टा रुष्टा कामान सकलान अभीष्टान त्वामाश्रितानां न विपन्नानां त्वामाश्रिताया शयतां प्रयान्ति एतत्कृतं जगदलं त्वयाद्य धर्मदृशां देवि महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या विद्या सुशास्त्रे सुविवेक दीपे स्वादेशु आके सुचकात्वदन्या मम त्वगर्ते तिमांधकारे बिभ्रामयते तदतीव विश्वं रक्षांसि यत्रो ग्रविशाश्च नागा यत्रारयो दस्युबलानि यत्र दावानलो यत्र तथाब्धि मध्ये तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरि त्वं परिपासि विश्वं विश्वात्मिका धारयसि विश्वं विश्वेश
ප්‍රසිද පරිපාලය නෝඩිවිතේ නිත්‍යං යථාසුර පදාදරුණයිව සත්‍යා පාපානි සර්වතගතාං ප්‍රසමං නයාසෝ උත්පාත පාකජනිතාං ශමෝ උපසර්ගාං ප්‍රදතානං ප්‍රසීදත්වං දේවි විස්වාර්තිහාරිණී තෛලෝක්‍යවාසිනාමින්දේ ලෝකානාං වරදාහව දෙව්‍යවාචා වරදාහං සුරගණා වරං ජන මනසෙච්ඡතා තං මෘණ ත්වං ප්‍රයච්ඡාමි ජගතාමුපකාරකම් දේවාහුචු සර්වාබාධා ප්‍රසමනම් ත්‍රෛලෝක්‍යස්යාඛිලේශ්වරි ඒවමේව ත්වයා කාර්ය මස්මද්වැහිමිනාසම් දෙව්‍යවාචා වෛවසුතන්තරේ ප්‍රාප්තේ අෂ්ටාවිංශති මේ යුගේ සුන්දර සුන්දස්සෛවාණ්ඩාමෘත්පත්ස්යති මාසුරං නන්දගෝපිනී හේජාතා යසෝදා සර්ගණ සම්භවා නන්දගෝපිනී හේජාතා යසෝදා ගණ සම්භවා තස්තුනාසීස්යාමි විද්‍යාචර නිවාසනේ පුනරක්පති රෞද්‍රේණාම් රූපේණි පෘථ්වී තලේ අවතී ජනිස්සාමි වැප්‍රචිත්තාං සුදානවාන් සතානුග්‍රාම බප්‍රචිත්තාන මාසුරාම රක්ඛාදන්තා හොරිස්සන්ති දාඩිමේ කුසුමෝ රක්ඛාදන්තා හොරිස්සන්ති දාඩිමේ කුසුමෝ සතුමාන් දේවතා ත්වගේ මත්තලෝකී චමානවා ස්තුවන්තෝ ව්‍යාහරි යන්ති සත්තං රක්ඛන්ති කෝ ඕය ශාස්ත්‍ර මාර්ගිකා මනාදිකා මනං පති මොනිදී සංසුතා භූමෝ සම්භවේ ජාමි වනිදා සම්භවිෂ්‍යති
तस्मान् मैकन्मात्म्यं पठितव्यं समाहितये श्रोतव्यं च सदा भक्त्या परं स्वस्तैनं हितत् उपसर्गान् शेखांस्तु महामारी समुद्भवान् तदा त्रिविधमुत्पातं माहात्म्यं समये मम यत्रैतत् पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितं बलिप्रदाने पूजाय मग्निकार्ये महोत्सवे सर्वमुमैतच्चरितमुच्चार्यं श्राव्यमेन च जानता जानता वापि बलिपूजां तथा कृतां प्रीतिचिष्याम्यहं प्रीत्या बलि होमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वाबाधा निर्मुक्तो धनधान्य सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभा पराक्रमं सिद्धेषु जायते निर्भयः पुमान् कृत्वा संशयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृणुतां शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने गृहपीडासु चोग्रासु माहात्म्यं शृणुयान् मम उपसर्गासमं यान्ति गृहपीडाश्च दारुणाः दुःस्वप्नं च निर्भिर्दृष्टं सुस्वप्नमुपजायते बालग्रहाविभूतानां बालानां शान्तिकारकं सङ्घातभेदे च नृणां मैत्रीकरणमुत्तमं दुर्वृत्तानां शेषानां बलहानिकरं परं रक्षो भूतपिशाचानां पठनादेविनाशनं सर्वं वैतन्माहात्म्यं मम सन्निधिकारकम् सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्भूमैः प्रोक्षणीयैर्हर्निशम् अन्यैश्च विधैर्भोगैः प्रदानैः वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सुकृत्सोचरिते श्रुते श्रुतं हरति पापानि यथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं जन्मे दुष्टदैत्यनिवर्धनं तस्मिन् श्रुते वैरीकृतं भयं पुंसां न जायते युष्माभिः स्तुतयो याश्च याश्च ब्रह्मर्षिभिः कृता ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति सुवाङ्मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वापितः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो बद्ध्यो वन्दगतोऽपि वा आघूर्णितो वा वातेन स्थिता पोते मार्णवे पतत्सु चापि शस्त्रेषु संग्रामे वृषदारुणे सर्वाबाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन् ममैतच्चरितं नरो मुञ्चेत् संकटात् मम प्रभावात् सिंहाद्या दस्यो वैरिणस्तथा मम प्रभावात् सिंहाद्या दस्यो वैरिणस्तथा दूरादे पलायन्ते स्मरतश्चरितं मम हरिशिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तर्धीयता तेऽपि देवानि आतङ्का स्वाधिकारान्यथातुरा यज्ञभागभुजा सर्वे चक्रुर्विनिहतारया दैत्याश्च दिव्यानीते शुम्भे देवि कौजुधे जगद्विध्वंसिनी तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषा पातालमाययोः एवं भगवती देवी शानित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनम् तैतन्वह्यते विश्वं सैविश्वं प्रसूयते सायाचिता च विज्ञानं तुष्टारिद्धिं प्रयच्छति व्याप्तं कैकसकलं ब्रह्माण्डं मनुजेश्वर महाकाल्या महाकाले महामारी स्वरूपया शैलकाले महामारी शैलसृष्टिर्भवत्यया स्थितिं करोति भूतानां शैलकाले सनातने भवकाले नृणां शैव लक्ष्मीवृद्धिप्रदागे शैवाभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पै धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रांश्च मतिं धर्मे गतिं शुभां ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये
फलस्तुतिर्नाम द्वादश ॐ तत्सत् ॐ तत्सत् ॐ तत्सत्। अथ त्रयोदशोऽध्यायः ध्यानम्। ॐ बालाड्मण्डलाभासां चतुर्वाहुं त्रिलोचनां पाशां पुष्पराभीतिं धारयन्तीं शिवां भजे। ॐ ऋषिरुवाच एतत्ते कैटं भूपा देवी महात्म्यमुत्तमम् एवं प्रभावासा देवी तेजं धार्यते जगत् विद्यार्थैव क्रियते भगवद्विष्णुमायया या तु मे स्वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमिष्यन्ति चापणे तां वै महाराजा शरणं परमेश्वरेण आराधिता सेवनीनां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इन्द्रस्य वचः श्रुत्वा सुरथा सनरादिपः प्रणिपत्य महाभागं तं लिखिं संस्कृतव्रतं निर्विण्डोति ममत्वेन राज्यापहरणेन च जगाम सद्यस्तपसि स च वैश्यो महामुने सन्दर्शनार्थ मुम्बाया नदीकुलेन संस्थितः स च वैश्यस्तपस्तेऽपि देवि सूक्तं पदं जपन् तौ तस्मिन् पुलिने देव्या कृत्वा मूर्तिं महीमयीं अर्हणां च क्रतुस्तस्या पुष्पधूपानि तर्पणैः निराहारौ एताहारौ तन्मनस्थौ समाहितौ दत्तोस्तौ बलिं चैव निजगात्रास्य मुक्षितम् एवं समाराधयतो स्त्रिभिर्वरशैर्यतात्मनो परितुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका। देव्युवाच यत् प्रार्थ्यते त्वया भूपा त्वया च कुलनन्दन मत्तस्तत् प्राप्यतां सर्वं परितुष्टा ददामि तत्। मार्कण्डेय उवाच तथोपप्रेम भोराज्य वैभ्रंसन्य जन्मनि अत्रैव च निजं राज्यं तत्सत्रुबलं बलात् सोऽपि वैश्यस्तो ज्ञानं बभ्रेण मानसः ममित्यहमीति प्राज्ञः सङ्गविच्युतिकारकं। देव्युवाच स्वल्पैरहो भेदनृपते स्वं राज्यं प्राप्स्यति भवान् हत्वा रिपुनस्खलितं तव तत्र भविष्यति मृतश्च भूया सम्प्राप्य जन्मदेवादिव स्वतः सावर्णिको नाम भवान् भूमि भविष्यति। वैश्यराजतयायश्च परोऽस्मत्तो विवाञ्छितः तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति। मार्कण्डेय उवाच इन्द्रत्वा तिरोर्देवी यथा विनष्टं बलं बभूवान्तरिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं दिव्या वरं लब्ध्वा सुरथा क्षत्रियः सभा सूर्या जन्म समासाद्य सावर्ण्येण भविता मनुः एवं दिव्या वरं लब्ध्वा सुरथा क्षत्रियः सभा सूर्या जन्म समासाद्य सावर्ण्येण भविता मनुः। क्लीं ॐ श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये सुरथ वैश्योर्वरप्रदानं नाम त्रयोदश ॐ तत्सत् ॐ तत्सत् ॐ तत्सत्।